प्रैक्टिस பண்ணேனா हरि ओम जी இல்ல மே 5th க்கு அப்புறம் நிறுத்தானே ஆனந்தவல்லி எடுத்துக்கோங்க ஒரு ரீஸ்டார்ட் ஓகே இது ஒரு ऑडियो क्लियर है जी ஆடியோ கிளியரா இல்லையா हां இப்போ ஓகேவா नमस्ते जी ஓகே இல்ல ஆனந்தவல்லி எடுத்துக்கோங்க we will நமஸ்தே ஜி ஹரி ஓம் we will start with ஆனந்தவல்லி திருப்பி ஒரு தடவை ஃபுல்லா பண்ணிடுவோம் ஓகே பிரம்மானந்தவல்லி பிரம்மானந்தவல்லி इति प्रश्नम् हरि ओम जी ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती दीर्नामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् भुवनेश्वरी जी हरि ओम हाँ। ओम सहना भवतु ओम सहना भवतु ओम सहना भवतु सहनौ भुनक्तु सहनौ भुनक्तु सहनौ भुनक्तु सह वीर्यं करवावहै सह वीर्यं करवावहै सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै तेजस्विनावधीतमस्तु मा विद्विषावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति ओम शांति शांति शांतिः ओम शांति शांति शांतिः ब्रह्मविदा आप्नोति परम् ब्रह्मविदा आप्नोति परम् ब्रह्मविदा आप्नोति परम् तदेशाभ्युक्ता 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 सत्यं ज्ञानमनन्तं ब्रह्म सत्यं ज्ञानमनन्तं ब्रह्म सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां परमे व्योमन् यो वेद निहितं गुहायां परमे व्योमन् यो वेद निहितं गुहायां परमे व्योमन् நான் சொல்றது கேக்குறது எல்லாருக்கும் क्लियर है मामा yeah ओके
விட்டு விட்டு கேட்கற மாதிரி பிருகுவள்ளி இருக்கு. தானே சொல்லி கொடுக்குறேன். பேஜ் 17 ஸ்வஸ்வர வேத மந்திரங்கள்ல பேஜ் 17. द्वितीय प्रश्नम् ஓகே ஜி. கடைசியா என்ன கிளாஸ் கத்துன்னு இருந்தோமோ அதேதான் இது சொல்லு கடைசியதான். Audio is still feeble, Guruji. புரியல. Audio is not it's not great. What is- Voice பிரேக் ஆகுதா? ரொம்ப எங்கேயோ தூரத்துல இருந்து பேசுற மாதிரி இருக்கு. அப்பப்ப பிரேக் ஆகுது. Cut my headphones then. சில பேருக்கு ரைட்டா தான் இருக்கு. Usually it's much better. Okay. सत्यं ज्ञानमनन्तं ब्रह्म சத்யம் சத்யம் ஞானமனந்தம் பிரம்ம சத்யம் ஞானமனந்தம் பிரம்ம यो वेद निहितं गुहायां परमे व्योमन् சாரி கேட்கல, ஒரு நிமிஷம். यो वेद निहितं गुहायां ஒரு நிமிஷம். யோ வேத நிஹிதம் குஹாயாம் பரமே व्योमन् யோ வேத நிஹிதம் குஹாயாம் பரமே व्योमन् यो वेद निहितं गुहायां परमे व्योमन् யோ வேத நிஹிதம் குஹாயா பரமே व्योमन् யோ வேத நிஹிதம் குஹாயாம் பரமே व्योमन् सोऽश्नुते सोऽश्नुते सर्वान् सर्वान् कामान् सः कामान् सः सोऽश्नुते सर्वान् कामान् सः सोऽश्नुते सर्वान् कामान् सः सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति ब्रह्मणा विपश्चितेति ब्रह्मणा विपश्चितेति ब्रह्मणा विपश्चितेति ब्रह्मणा विपश्चितेति ब्रह्मणा विपश्चितेति तस्माद्वा तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः ये तस्मादात्मन आकाश सम्भूतः ये तस्मादात्मन आकाश सम्भूतः एतस्मादात्मन आकाशः सम्भूतः ये तस्मादात्मन आकाश सम्भूतः ये तस्मादात्मन आकाश सम्भूतः तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः
सम्भूतः तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशाद्वायुः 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 वायोरग्निः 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 अग्नेरापः अग्निरापः अग्निरापः अद्भ्यः पृथिवी अद्य पृथिवी अद्य पृथिवी पृथिव्या ओषधयः पृथिव्या ओषधयः पृथिव्या ओषधयः ओषधीभ्योऽन्नम् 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 अन्नात् पुरुषः अन्नात् पुरुषः अन्नात् पुरुषः स वा एष पुरुषो नरसमयः स वा एष पुरुषो नरसमयः स वा एष पुरुषो नरसमयः तस्येदमेव शिरः तस्येदमेव शिरः तस्येदमेव शिरः अयं दक्षिणः पक्षः अयं दक्षिणपक्षः अयं दक्षिणपक्षः अयमुत्तरः पक्षः अयमुत्तरपक्षः अयमुत्तरपक्षः अयमात्मा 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 इदं पुच्छं प्रतिष्ठा इदं पुच्छं प्रतिष्ठा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति तदभ्येष श्लोको भवति तदभ्येष श्लोको भवति हरि ओम् अन्नाद्वै प्रजाः प्रजायन्ते अन्नात्वै प्रजा प्रजायन्ते अन्नात्वै प्रजा प्रजायन्ते या काश्च पृथिवीगश्रुताः यागसपृथिवीगुं श्रिता यागश्च पृथिवीगुं श्रिता अथो अन्ने नैव जीवन्ति अधे अन्ने नैव जीवन्ति अधे अन्ने नैव जीवन्ति अथो अन्ने नैव जीवन्ति अधो अन्ने नैव जीवन्ति अधो अन्ने नैव जीवन्ति अतैन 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 तपियन्त्यन्ततः तपियन्त्यतः तपियन्दत्यः तपियन्त्यन्ततः तपियन्ततः तपियन्त्यतः ఒరే నిమిషం just I want to change my place just 1 minute
अति न तथैन सबीजं तथैन सबीजं It should be better maybe. Ataynadapiyantyantataha अतैन तपीयं यन्ततः अतैन तपीयं तनः Tapiyantyantataha तपीयं यन्ततः तपीयं यत्तनः Annagum hi bhutanam jeshtam अन्नहिं भूतानां ज्येष्ठं अन्नहिं भूतानां ज्येष्ठं Annagum hi bhutanam jeshtam अन्नहिं हितं भूतानां ज्येष्ठं अन्नहिं भूतानां ज्येष्ठं Tasmaat sarvau shadamuchyate तस्मात् सर्वोषधमुच्यते तस्मात् सर्वोषधमुच्यते Sarvam vaite namapnuvanti सर्वं वै नोप्माप्नुवन्ति सर्वं वै ते प्राप्नुवन्ति Sarvam vaite namapnuvanti सर्वं वै ते न प्राप्नुवन्ति सर्वं वै ते ज्ञानमाप्नुवन्ति Yenam brahmopasate येनं ब्रह्मोपासते येनं ब्रह्मोपासते Annagum hi bhutanam jeshtam अन्नहिं भूतानां ज्येष्ठं अन्नहि भूतानां ज्येष्ठं Tasmaat sarvau shadamuchyate तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते Annaat bhutani jayante अन्नात् भूतानि जायन्ते अन्नात् भूतानि जायन्ते jhatanyannena vardante जाधान्यन्ने वर्धन्ते जाधान्यन्ने वर्धन्ते adhyateti cha bhutani अद्यते सितभूतानि tasmadannam taduchyata iti तस्मा अन्नं ततुश्च इति तस्मा अन्नं ततुश्च इति tasmadva etasmadannarasamayat तस्मात् त्वा ये तस्मात् प्राण
रसमयात् तस्मान् एतस्मान्न रसमयात् तस्माद्वा ये तस्मादन्न रसमया तस्मात् एतस्मात् न रसमयात् तस्मात् एतस्मात् न रसमयात् अन्योन्तर आत्मा प्राणमयः अन्योन आत्मा प्राणमयः अन्योन्दर आत्मा प्राणमयः तेनैष पूर्णः तेषन्न पूर्णः तेषैन पूर्णः तेनैष पूर्णः तेनैष पूर्णः तेनैष पूर्णः स वा एष पुरुषविद एव स वा एष पुरुषविद एव स वा एद पुरुषविद एव तस्य पुरुषविदथा तस्य पुरुषविदधाम् तस्य पुरुषविदधाम् अन्वयं न वयं पुरुषविदः अन्वयं पुरुषविदः अन्वयं पुरुषविदः तस्य प्राण एव शिरः तस्य प्राण एव शिरः तस्य प्राण एव शिरः व्यानो दक्षिणः पक्षः व्यानो दक्षिणपक्षः व्यानो दक्षिणपक्षः अपान उत्तरः पक्षः अभान उत्तरपक्षः अभान उत्तरपक्षः आकाश आत्मा आकाश आत्मा आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा पृथिवी पुच्छं प्रतिष्ठा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति तदप्येषु श्लोको भवति तदप्येष श्लोको भवति बालमुरली कृष्णा जी प्राणं देवा अनुप्राणन्ति प्राणं देवा अनुप्राणन्ति प्राणं देवा अनुप्राणन्ति मनुष्या पशवश्चये मनुष्या पशवश्च ये मनुष्या पशवश्च ये प्राणो हि भूतानामायुः प्राणो हि भूतानामायुः प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते तस्मात् सर्वायुषमुच्यते तस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति सर्वमेव त आयुर्यन्ति सर्वमेव त आयुर्यन्ति ये प्राणं ब्रह्मोपासते ये प्राणं ब्रह्मोपासते ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः प्राणो हि भूतानामायुः प्राणो हि भूतानामायुः
तस्मात् सर्वायुषमुच्यत इति तस्मात् सर्वायुषमुच्यत इति तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शारीर आत्मा तस्यैष एव शरीर आत्मा तस्यैष एव शरीर आत्मा तस्यैव एव शारीर आत्मा तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा यः पूर्वस्य यः पूर्वस्य यः पूर्वस्य तस्माद्वा ये तस्मात् प्राणमयात् तस्मात् वा ये तस्मात् प्राणमयात् तस्मात् वा ये तस्मात् प्राणमयात् अन्योन्तर आत्मा मनोमयः अन्योन्तर आत्मा मनोमयः अन्योन्तर आत्मा मनोमयः तेनैष पूर्णः तेनैष पूर्णः तेनैष पूर्णः स वा एष पुरुषविद एव स वा एष पुरुषविद एव स वा एष पुरुषविद एव तस्य पुरुषविदताम् तस्य पुरुषविदताम् तस्य पुरुषविदताम् अन्वयं पुरुषविदः अन्वयं पुरुषविदः अन्वयं पुरुषविदः तस्य यजुरेव शिरः तस्य यजुरेव शिरः तस्य यजुरेव शिरः ऋग्दक्षिणः पक्षः ऋक्दक्षिणः पक्षः ऋक्दक्षिणः पक्षः सामोत्तरः पक्षः सामोत्तरः पक्षः सामोत्तरः पक्षः आदेश आत्मा आदेश आत्मा आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा अथवा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा पुच्छं प्रतिष्ठा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा अथर्वाङ्गिरस्पुच्छं प्रतिष्ठा अथर्वाङ्गिरस्पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति ततप्येष श्लोको भवति ततप्येष श्लोको भवति
गोविंदराजन जी यथो वाचो निवर्तन्ते यतो वाचो निवर्तन्ते यतो वाचो निवर्तन्ते अप्राप्य मनसा सह अप्राप्य मनसा सह अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् आनन्दं ब्रह्मणो विद्वान् आनन्दं ब्रह्मणो विद्वान् न बिबेति कदाचनेति न बिभेदि कदाचनेति न बिभेदि कदाचनेति न बिबेति कदाचनेति न बिभेदि कदाचनेति न बिभेदि कदाचनेति तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा यः पूर्वस्य यः पूर्वस्य तस्माद्वा ये तस्मान्मनोमयात् तस्मात् वा एतस्मान् मनोमयात् तस्मात् वा एतस्मान् मनोमयात् अन्योन्तर आत्मा विज्ञानमयः अन्योन्तर आत्मा विज्ञानमयः अन्योन्तर आत्मा विज्ञानमयः तेनैष पूर्णः तेनैष पूर्णः तेनैष पूर्णः स वा एष पुरुषविद एव स वा एष पुरुषवित एव स वा एष पुरुषवित एव तस्य पुरुषविदताम् तस्य पुरुषवितताम् तस्य पुरुषवितताम् अन्वयं पुरुषविदः अन्वयं पुरुषवितः अन्वयं पुरुषवितः तस्य श्रद्धैव शिरः तस्य श्रद्धैव शिरः तस्य श्रद्धैव शिरः ऋतं दक्षिणः पक्षः रुदं दक्षिणपक्षः रुदं दक्षिणपक्षः सत्यमुत्तरः पक्षः सत्यमुत्तरपक्षः सत्यमुत्तरपक्षः योग आत्मा योग आत्मा योग आत्मा महपुच्छं प्रतिष्ठा महपुच्छं प्रतिष्ठा महपुच्छं प्रतिष्ठा कदप्येष श्लोको भवति ततप्येष श्लोको भवति ततप्येष श्लोको भवति गोपालन जी हरि ओम जी नमस्कार विज्ञानं यज्ञं तनुते विज्ञानं यज्ञं धनुदे विज्ञानं यज्ञं तनुदे कर्माणि तनुतेऽपि च कर्माणि तनुदेऽपि च कर्माणि तनुदेऽपि च विज्ञानं देवाः सर्वे विज्ञानं देवा सर्वे विज्ञानं देवा सर्वे
ब्रह्मज्येष्ठमुपासते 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 विज्ञानं ब्रह्म चेद्वेद विज्ञानं ब्रह्म चेद्वेद विज्ञानं ब्रह्म चेत्येद तस्माच्चेन्न प्रमाद्यते तस्माच्चेन्न प्रमाद्यति तस्माच्चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा शरीरे पाप्नो हित्वा शरीरे पाप्नो हित्वा शरीरे पाप्मनो हित्वा शरीरे पाप्मनो हित्वा शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति सर्वान् कामान् समश्नुत इति सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा यः पूर्वस्य यः पूर्वस्य तस्माद्वा एतस्माद् विज्ञानमयात् तस्मात् वा एतस्मात् विज्ञानमयात् तस्मात् वा एतस्मात् विज्ञानमयात् अन्योन्तर आत्मानन्दमयः अन्योन्दर आत्मानन्दमय अन्योन्दर आत्मानन्दमय अन्योन्तर आत्मानन्दमयः अन्योन्दर आत्मानन्दमय अन्योन्दर आत्मा आनन्दमय तेनैष पूर्णः तेनैष पूर्णः तेनैष पूर्णः स वा एष पुरुषविद एव स वा एष पुरुषविद एव स वा एष पुरुषविद एव तस्य पुरुषविदताम् तस्य पुरुषविदताम् तस्य पुरुषविदताम् अन्वयं पुरुषविदः अन्वयं पुरुषविद अन्वयं पुरुषविद अन्वयं पुरुषविदः अन्वयं पुरुषविदः अन्वयं पुरुषविदः तस्य प्रियमेव शिरः तस्य प्रियमेव शिरः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः मोदो दक्षिणपक्षः मोदो दक्षिणपक्षः प्रमोद उत्तरः पक्षः प्रमोद उत्तरपक्षः प्रमोद उत्तरपक्षः आनन्द आत्मा आनन्द आत्मा आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा ब्रह्मपुच्छं प्रतिष्ठा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति तदप्येष श्लोको भवति तदप्येष श्लोको भवति जयेन्द्रन जी
असन्नेव स भवति असन्नेव स भवति असन्नेव स भवति असद्ब्रह्मेति वेद चेत् असद्ब्रह्मेति वेदसेत् असद्ब्रह्मेति वेदसेत् अस्ति ब्रह्मेति चेद् वेद अस्ति ब्रह्मेति चेत् वेदः वेद अस्ति ब्रह्मेति चेत् वेद सन्तमेनन्ततो विदुरिति सन्तमेनं ततो विदुरिति सन्तमेनं ततो विदुरिति सन्तमेनन्ततो विदुरिति सन्तमेनं ततो विदुरिति सन्तमेनं ततो विदुरिति तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा यः पूर्वस्य यः पूर्वस्य तस्माद्वा तस्मात् वा तस्मात् अथातोऽनुः प्रश्नाः अतादोनु प्रश्ना उता विद्वा नमुं लोकं प्रेत्य उता विद्वानमुं लोकं प्रेद्य उता विद्वानमुं लोकं प्रेद्य उता विद्वा नमुं लोकं प्रेत्य उदा उदा विद्यानमुं उदा विद्वानमुं लोकं प्रेत्य कश्चन गच्छति सच्च न गच्छति कश्चन गच्छति कश्चन गच्छति कश्चन गच्छति आहो विद्वानमुं लोकं प्रेत्य आहो विद्वानमुं लोकं प्रेद्य आहो विद्वानमुं लोकं प्रेत्य कश्चित् समश्नुता कश्चित् समस्तुता कश्चित् समस्तुता कश्चित् समश्नुता कश्चित् समश्नुता कश्चित् समश्नुता सोकामयत शोकामयत बहुस्यां प्रजा ये येति बहुश्यां प्रजायेति बहुश्यां प्रजायेति सतपोतप्यत सदबोधप्यत सतपस्तप्त्वा सदबस्तप्त्वा इदगुं सर्वमसृजत इतमगं सर्वमसृजत यदिदं किञ्च यदिदं किञ्च तत्सृष्ट्वा तदृष्ट्वा
तदेवानुप्राविशत् तदेवानुब्राविशत् तदेवानुब्राविशत् तदनुप्रविश्य तदनुब्रविश्य सच्चत्यच्छाभवत् तच्छत्यत्सभवत् सच्छत्यत्सभवत् निरुक्तं च निरुक्तं च निरुक्तं च निरुक्तं च निरुक्तं च निरुक्तं च निलयनं च निलयनं च निलयनं च निलयनं च निलयनं च निलयनं च विज्ञानं च विज्ञानं च विज्ञानं च विज्ञानं च विज्ञानं च विज्ञानं च सत्यं च नृतं च सत्यमभवत् सत्यं चानृतं च सत्यमभवत् सत्यं चानृतं च सत्यमभवत् यदिदं किञ्च यदिदं किञ्च यदिदं किञ्च तत्सत्यमित्याचक्षते तत्सत्यं मिथ्यासाक्ष्यते तत्सत्यमिच्छासदचते तत्सत्यमित्याचक्षते तत्सत्यमिथ्यासाक्ष्यते तत्सत्यमिथ्यासाक्ष्यते तदप्येष श्लोको भवति तदभ्येष श्लोको भवति तदभ्येष श्लोको भवति श्रीविद्याजी ஹரிஓம் ஜி அந்த கஷ்டித் சமஷ்ணுதா ஊ 3 மாத்திரை நிறுத்தணும்னு இல்லையா அது அந்த ஊக்கு அப்புறம் இருக்கிற ஊக்கும் 3 மாத்திரை நிறுத்தணுமா இல்லையே कश्चित् समश्नुता ऊ कलाराजन जी असध्वा इदमग्र आसीत् असद्वा इदमग्र आसीत् असद्वा इदमग्र आसीत् ततो वै सदजायत ततो वै सदजायत ततो वै सदजायत सदजायत ततो सदजायत सदजायत तदात्मानगस्वयमकुरुत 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 तस्मात् तत्सुकृतमुच्यत इति तस्मात् तत्सुकृतमुच्यत इति तस्मात् तत्सुकृतमुच्यत इति यद्वै तत्सुकृतम् यद्वै तत्सुकृतम् यद्वै तत्सुकृतम् रसो वै सः रसो वै सः रसो वै सः रसगृह्येवायं लब्ध्वानन्दे भवति रसगुह्येवायं लब्ध्वा नन्दी भवति रसगुह्येवायं लब्ध्वा नन्दी भवति को ह्येवान्यात् कः प्राण्यात् को ह्येवान्यात् कः प्राण्यात् को ह्येवान्यात् कः प्राण्यात् यदेष आकाश आनन्दो न स्यात् यदेष आकाश आनन्दो न स्यात्
यदेश आकाश आनन्दो न स्यात् येष ह्येवानन्दयाति येष ह्येवानन्दयाति येष ह्येवानन्दयाति यदा ह्येवैष एतस्मिन् यदा ह्येवैष एतस्मिन् यदा ह्येवैष एतस्मिन् अदृश्येनात्म्ये अदृश्येनात्म्ये अनिरुक्ते निलयने अनिरुक्ते निलयने अभयं प्रतिष्ठां विन्दते अभयं प्रतिष्ठां विन्दते ये तस्मिन्नदृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते एतस्मिन् दृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते एतस्मिन् दृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते यदा ह्येवैष एतस्मिन्नदृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते यदा ह्येवैष एतस्मिन् दृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते यदा ह्येवैष एतस्मिन् दृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते अतसो भयं गतो भवति अतसो भयं गतो भवति यदा ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते यदा ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते अत तस्य भयं भवति अत तस्य भयं भवति तत्त्वेव भयं विदुषो मन्वानस्य तत्त्वेव भयं विदुषो मन्वानस्य तदप्येष श्लोको भवति तदप्येष श्लोको भवति Next week கொலப்பஞ்சி நாளைக்கு உங்களோட ஸ்டார்ட் பண்ணுவோம். ஓகே, we'll do tomorrow. ஓகே, பிராக்டிஸ் பண்ணுவோம். என்ன மறந்துடாதீங்க. ओम शांति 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 यदक्षर पदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि समक्षपुरुषोत्तम अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर हरि ओम तत्सत् ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति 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 हरि ओम श्री गुरुभ्यो नमः हरि ओम थैंक यू हरि ओम धन्यवाद celebration लग हरि ओम थैंक यू today is the 100th class tomorrow